धूप लगते ही आपका शत्रु पिघल जाएगा। ये बात सुनने में शायद आपको अजीब लग रहा होगा भक्तों, लेकिन सूर्य देव का ये चमत्कारी मंत्र आपके उन सभी शत्रुओं को पिघला देगा जिन शत्रुओं के दिल में आपके प्रति जरा सा भी दया और सहानुभूति नहीं है। जो शत्रु आपको आहत करने के लिए अनेकों षड्यंत्र रचता रहता है, उन सभी दुष्ट शत्रुओं के ऊपर इस मंत्र का प्रभाव होते ही आपका पीछा करना छोड़कर अपने कर्मों का फल भुगतने लगेगा। भक्तों, शास्त्रों के अनुसार सूर्य देव प्राणियों को जीवित रखने के लिए हमेशा दिव्य ऊर्जा प्रदान करते रहते हैं, लेकिन इस धरती पर कुछ ऐसे पाप बुद्धि वाले दुष्ट शत्रु पाए जाते हैं जो सूर्य देव द्वारा प्रदान किए गए ऊर्जा का दुरुपयोग करके किसी भी भले इंसान को निगलने के लिए हमेशा तत्पर रहते हैं। उन सभी दुष्ट विचार वाले पापी शत्रुओं को नाश करने के लिए आज मैं सूर्य देव का एक बहुत ही चमत्कारी मंत्र का उच्चारण पाठ करने जा रहा हूँ, जिस मंत्र उच्चारण पाठ को श्रवण करके आप भी अपने सभी शत्रुओं से मुक्त होकर सभी सुखों से परिपूर्ण हो सकते हैं। भक्तों, अपना कर्म सही रखें और समय मिले तो सूर्य देव का ध्यान करते हुए जीवन भर शत्रु बाधा से मुक्त रखने और सभी सुखों से परिपूर्ण करने की विनती सूर्य देव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को मोबाइल में बजाकर पूरा 108 बार जरूर सुने। मंत्र खत्म होते ही सूर्य देव आपके जीवन से शत्रु बाधा खत्म करके आपकी सभी मनोकामनाओं की पूर्ति करना प्रारंभ कर देंगे। भक्तों, क्योंकि सूर्य देव का ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्य सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्ण सदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः। हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो न मथनः शम्भोस्तष्टामार्तण्डकोऽंशुमान्। शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्ड कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डकोऽंशुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। आदित्यः सविता सूर्यः खगः पूषा गर्भास्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदस्रः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरो नामथनः शम्भोस्तष्टा मार्तण्डे कोंसुमान् शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्य देव पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। आपकी सभी मनोकामनाओं की पूर्ति जल्द होगी भक्तों।